धूमकेतुगणाचक्षोपानस्तुगजाननः प्रबन्धाचोपकरणो हेरम्भोस्कन्दपूर्वजः बालशैतानिनामानि पटे सुविधाविद्यारम्भे विवाहे च प्रवेशे निर्गमे यथा सङ्ग्रामे सर्वकालेषु विघ्नस्तस्तमजायते। ओम प्रणम्य सरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्वरे नित्यं वालोकाम्यार्थसिद्धेः प्रथमं वक्रतुण्डं च एकदन्तं तृतीयं तृतीयं कृष्णपिण्डाक्षं जवत्वं कीर्तनम् अम्भोदरं पञ्चमं च षष्ठं विकटमेवचः सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं च विनायकम् एकादशं गणपतिं द्वादशं त्रिजानं द्वादशैकानिनामानि दशञ्जन्यपटे नवयं तस्य सर्वसिद्धिकरं तपो विद्यार्थलभते विद्याम् अनाथलभते धनाम् आयुष्यान्तलभते आयुष्याम् आरोग्यान्तलभते आरोग्याम् उद्योगान्तलभते उद्योगान्तलभते विवाहान् अमापुत्रान्तलभते मोक्षान्तलभते मोक्षान्ते गणपतिस्तोत्रं श्रद्धेर्वासे कलं तस्य जोगामहेतस्तराचित्राणि समर्पयेत्। नमो नमस्ते रुद्राय नमस्ते रुद्रमन्यवतो ऋषभे नमः नमस्ते स्तुवन्मणिवामनमस्ते नमः राजाधिश्वरमात्मं गुरुवरे नमोशिवाकरस्याहारवरधानुद्धं गुणः आदेव दक्षिणाकरोलगोषामानकाशिनी विनानिस्कन्दसुन्दरकाव्यचिन्ताविनाकशैः आंशिविसन्तहस्ते दिवसस्पतये शिवाङ्गिरितां परमानीलं सेविपुरुषं जगदशिवे नमस्कारपरमविशाक्षरदामसि राम सर्वक्षरं मनासकर्गोषविदस्तरनमोदिगोषित अहीनं च सर्वाणां सर्वाः सर्वाणामिव असो यस्थां गौरवप्रभुत्वस्वङ्गरः येषे वाङ्गं विग्रहः अभितो वृक्षसुताः ततस्ततो विषाणं देवदेवते असो योगसर्पतिदेवदेवदेवदेवं भोगाकृष्णकाव्यः तदैकं विश्वभूतान् सुदुष्करुणयादिनः नमोस्तुल्यदेवावसास्ताक्षायं विषेहे अतोहे तस्य दत्त्वानं तेभ्यो बन्धमशापमञ्जुलं नमस्तोयोजना नास्तते अस्ति दोनावराकामगौरवनावसत्यामरस्वं सहस्राक्षः शिवे शिवे शिवसंशामुखादो रसवनावहारुज्वलनमपवर्तिनिशं गोवाणवाकुन्तः आमेशं विशेषवारूढसंशन्तियातकेतरुस्तवहस्ते बभूवते गणिवो विनास्मान् विश्वकस्तरक्षिणा पठितनामस्ते अस्माः विधायात्रां दुष्टमेघे द्वाभ्यामृते नमो मामुभ्यामृतवन्मने परितेयन्मलयस्वान् भक्तविश्वकरायोगाक्षरस्तरमहे अस्मन् देवतं संवदे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय जगन्नाथाय भगवन्तकाय विधात्